पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम्। तर्हि अग्रे सरामः। अद्य प्रथमः श्लोकः पर्याप्तः। शीतल भगिनी, भवती उक्तवती स्वाध्यायरूपेण किञ्चित् पठितवती इति। इदानीं तत्र शिशुपालवधं, तत्र नारदस्य आगमनम् इति तत्र शिशुपालवधस्य आरम्भिकभागः कथारूपेण अत्र अस्ति। भवती पठितवती वा काव्यकथां? आं महोदय। अस्तु, तत्र किमपि कोऽपि प्रश्नः अस्ति वा? नास्ति महोदय। नास्ति। भवती सर्वम् अवगतवती? तथा एव अहं चिन्तयामि। अस्तु, सम्यक् सम्यक्, उत्तमम्। विजया भगिनी, भवती उक्तवती निमिषद्वयं वा भवती किञ्चित् पठितवती इति। किं पठितवती? अहं महोदय गतसप्ताहे न आगतवती। तत्कारणं भवतः रेकार्डिङ्ग् अर्धभागं श्रुतवती पूर्वम्, अर्धभागं श्रुतं प्रयत्नं कृतवती। इत्युक्ते इदानीं वर्गसमये स्वाध्यायः। अस्तु अस्तु, सम्यक्। तर्हि तत्र इदानीं वयं कुर्मः, वयं सर्वे तत्र सत्यं शीतलभगिनी तु एकवारं पठितवती अस्ति, चिन्ता नास्ति। सो शीतलभगिनी, भवती किं करोतु, तत्र प्रश्नाः सन्ति, 5 प्रश्नाः। भवती प्रश्नानाम् उत्तराणि भवती लिखतु, अस्तु वा? तत्र अनन्तरं तत्र विजया भगिनी, प्रिया भगिनी, राशिनी भगिनी च भवत्यः काव्यकथां पठन्तु। पेज् 11 शिशुपालवधं नारदस्य आगमनम् इति अस्ति। भवत्यः तिस्रः तां कथां पठन्तु। शीतल भगिनी कथायाः अधः ये प्रश्नाः सन्ति प्रश्नानाम् उत्तराणि लिखति, अस्तु? इदानीं कैलिफोर्निया मध्ये 10:22 अस्ति। सो 10:30, 8 मिनिट्स् यावत् समयः, अस्तु वा? अनुवर्तयामः। तर्हि तत्र विजया भगिनी पठितवती वा काव्यकथाम्? आं महोदय, अहं प्रश्नमपि लिखितवान्, उत्तराणि अपि लिखितवती, सम्यक्। अस्तु, तर्हि रोशिनी भगिनी, भवत्याः समीपे पुस्तकम् अस्ति किल? आं महोदय, द्वितीयपुस्तकमेव न? द्वितीयपुस्तकं नास्ति, शिक्षापुस्तकम्। I mean शिक्षा book number 2, right? बुक् नम्बर् 2? प्रायः बुक् नम्बर् 2 वा न जानामि। तत्र I have the 12 books separately, that's right. book number 1 भगिनी। Book 1. I read the book number 2. अहम् उक्तवान् किल, शिशुपालवधः इति, नारदस्य आगमनम् इति। अस्तु, चिन्ता नास्ति। भवती अनन्तरं कदाचित् प्रथमपुस्तकस्य अपि तत् पठतु, अस्तु वा? सम्यक् महोदय। तत्र शीतल भगिनी, प्रथमप्रश्नः कः? श्रीकृष्णं द्रष्टुं कः आगतवान्? उत्तरं किं विजया भगिनी? आं महोदय, श्रीकृष्णं द्रष्टुं नारदमहर्षिः द्वारकाम् आगतवान्। अस्तु, द्वितीयप्रश्नः कः विजया भगिनी? नारदः कस्य सन्देशं गृहीत्वा आगतवान्? कस्य सन्देशं गृहीत्वा आगतवान्? सरोजा भगिनी, भवती उत्तरं दातुं शक्नोति वा? आं महोदय, नमस्ते। देवेन्द्रस्य सन्देशं गृहीत्वा आगतवान्, नारदमहर्षि गृहीत्वा आगतवान्। पुनः तत्र विजया भगिनी, भवती पुनः प्रश्नः। नारदः कस्य सन्देशं गृहीत्वा आगतवान्? नारदः देवेन्द्रस्य सन्देशं गृहीत्वा आगतवान्। सम्यक्। तत्र यत्र प्रश्नः अस्ति तत्र उत्तरम्। एतादृश प्रश्नः यत्र भवन्ति, प्रश्नसूचक
पदम् यत्र अस्ति तद् कदाचित् कश्चित् प्रश्नः भवति तत्र एवं द्वित्राणि वाक्यानि लिखन्तु इति भवति तदा सः भिन्नः विषयः यत्र एकस्य अथवा पदद्वयस्य एव तत्र योजयित्वा उत्तरं लिखन्तु इति भवति तत्र यथा योग्यं प्रश्नवाक्यं यथा अस्ति तथैव भवतु प्रश्नसूचकपदं यत्र अस्ति तत्र उत्तरपदं योजयामः अस्तु वा अस्तु सम्यक् तर्हि तृतीयप्रश्नः कः रावणः पूर्वजन्मनि कः आसीत् अस्तु राशिनी भगिनी उत्तरं जानाति वा राशिनी भगिनी No, Mahodaya, Mom. I couldn't read that. हाँ चिन्ता अस्ति भवती एतत्तु सामान्यं ज्ञानं किल अस्माकं सर्वेषां सो रावणः क्षम्यतां रावणः इत्युक्ते रामायणसमयः रावणः पूर्वजन्मनि कः आसीत् अहं न जानामि अस्तु शीतल भगिनी कः आसीत् म्यूट् मध्ये अस्ति रावणः पूर्वजन्मनि हिरण्यकशिपुर्नाम दैत्यः आसीत् हिरण्यकशिपुः इति नाम आदृशः सः दैत्यः सः आसीत् रावणः सम्यक् तस्य राशिनी भगिनी भवती तत्र चतुर्थं प्रश्नं वदतु पेज् 12 कस्य दौर्जन्यम् असहनीयम् कस्य दौर्जन्यम् असहनीयम् शीतल भगिनी शिशुपालस्य भवती प्रश्नं पृच्छति शीतल भगिनी उत्तरं वदति शिशुपालस्य दौर्जन्यम् असहनीयम् सम्यक् अन्तिमः प्रश्नः शीतल भगिनी शिशुपालस्य वधात् किं भविष्यति विजया भगिनी उत्तरं शिशुपालस्य वधात् लोकोपकारं भविष्यति लोकोपकारं भविष्यति एकक्षणं लोकोपकारः वा लोकोपकारं वा लोकोपकारम् तथैव लिखितं वा अस्तु सम्यक् महोदय लोकस्य उपकारं वा तत् परिवर्तनमस्ति लोकस्य उपकारम् इति वा भवति अस्तु परन्तु लोकोपकारं सन्धि लोकः उपकारं किल न सन्धिः भिन्नः विषयः प्रथमं तु समस्तपदं समस्तपदं किं तद् ज्ञातव्यं समासः कथं भवति तद् ज्ञातव्यं समासः इत्युक्ते तत्र सामान्यतया किं भवति तस्मिन् विषये अनन्तरं वयं पठामः यदा कदापि समस्तपदम् इति भवति समस्तपदे तत्र के शब्दाः सन्ति इति प्रथमं ज्ञातव्यं तत्र उदाहरणम् अत्र लोकोपकार इति अस्ति तत्र शब्दाः के लोक इति एकः शब्दः अनन्तरं लोकः न लोक इति शब्दः उप इति तत्र एकः शब्दः एकरीत्या अनन्तरं कार इति अपरः शब्दः तत्र एवं लोक उपकार तथा भवति लोक इत्युक्ते किम् लोक इत्युक्ते सामान्य अर्थः कः लोकः इत्युक्ते सामान्य अर्थः कः जनः इति लोकः इत्युक्ते जनः सामान्य अर्थः जनः इति लोकाः समस्ता लोकाः सुखिनो भवन्तु लोकाः समस्ताः सुखिनो भवन्तु इति कदाचित् वयं वदामः किल लोकाः इत्युक्ते जनाः इति अर्थः अन्य अर्थः अपि अस्ति स्वर्गलोकः पाताललोकः इत्यादिकं
परन्तु सामान्य अर्थः लोकः इत्युक्ते जनः इति। अस्तु, उप इत्युक्ते किम्? सामान्यतया किम् अर्थं, कः अर्थः तत्र उप सः इति समीपे समीपम् इति अर्थः। समीप समीप यत्र समीपम् इति भवति तत्र उप इति वदामि। उपवासं अस्तु वा? तर्हि समीपम् इति अस्ति। तर्हि कारः इत्युक्ते किम्? उपकारः, तत्र करोति इति क्रियापदं, ततः तत्र भवति कर कार इति, इत्युक्ते करोति कारयति तथा। सो उपकारः इत्युक्ते सः अन्यजनः कोऽपि सः किमपि करोति, अपरः जनः द्वितीयः सः उपकारं करोति, इत्युक्ते यथा तत् कार्यं समाप्यते तथा किमपि करोति। एषः स्वयं कार्यं न करोति। उदाहरणं, इदानीं मम गृहे वर्षचतुष्टयात् पूर्वं विवाहः जातः मम पुत्र्याः। सो तत्र विवाहम् अहमेव तत्र कृतवान्, इत्युक्ते नाम मम पुत्र्याः विवाहः कारितवान्, परन्तु अन्ये जनाः साहाय्यं कृतवन्तः, उपकारं कृतवन्तः। ते तत् कार्यं ते न कृतवन्तः, कार्यम् अहं कृतवान्। विवाहस्य कार्यं यत् करणीयम् इत्युक्ते अहं मम पत्नी इत्यादयः वयं कृतवन्तः, परन्तु अन्ये जनाः साहाय्यं कृतवन्तः। किमपि साहाय्यं भवतु, तत्र व्यवस्थाकार्यं भवतु, किमपि भवतु, तद् उपकारः इति। ते स्वयं न कृतवन्तः, वयं कृतवन्तः। यथा वयं कर्तुं तत्र अस्माकं सामर्थ्यं भवति तथा ते उपकारं कृतवन्तः। उप इत्युक्ते क्लोस् टु डूयिङ्ग् इट् बट् डिड्न्ट् डू इट्, तथा अर्थः तत्र तदेव भवति उपकारः इति। लोकोपकारः इत्युक्ते लोकस्य उपकारः इत्येव अर्थः। लोकस्य उपकारः तत्र इदानीं तु भवत्यः उक्तवत्यः तद् नपुंसकलिङ्गे अस्ति इति। तर्हि तत्र कस्मिन् तत्र अनुच्छेदे अस्ति तद्? लोकोपकारमिति कुत्र अस्ति? पूर्वं यथा भवान् राक्षससंहारं कृत्वा लोकोपकारं कृतवान्। तर्हि लोकोपकारः इति पुल्लिङ्गे एव। लोकोपकारः भविष्यति तत्र, क्षम्यताम्। अहं चिन्तितवान् भविष्यति इति कथायाम् अस्ति, तर्हि I didn't want to go against what is there in the book. परन्तु लोकोपकारः इति अत्र तु द्वितीयविभक्तमस्ति। लोकोपकारं कृतवान्, लोकोपकारः, उपकारः इति तत्र पुल्लिङ्गशब्दः, अकारान्तः पुल्लिङ्गशब्दः। अस्तु वा? अस्तु, तर्हि सम्यक्। लोकस्य उपकारः लोकोपकारः, अथवा लोकानाम् उपकारः लोकोपकारः अपि भवति, चिन्ता नास्ति। अनन्तरं लोकाय उपकारमपि सम्यक् वा? लोकाय अपि सम्यक् एव, परन्तु अत्र प्रायः षष्ठी सम्यक् लोकस्य उपकारः। अस्तु, तर्हि सम्यक्। भवत्यः कृपया पुनः पठन्तु काव्यकथां, तत्र पेज् 11। अत्र प्रायः प्रथमे पुस्तके अपि सः एव पुटः स्यात्, पुटसङ्ख्यां न जानामि, तत्र तदनुगुणं भवन्तः कुर्वन्तु। अस्तु, इदानीम् तत्र यथा अहम् उक्तवान् आसं, कृपया पेज् 1 to 12 पर्यन्तं पठन्तु इति उक्तवान् आसं। भवत्यः पठितवत्यः स्युः। प्रश्नाः सन्ति चेत् अनन्तरं पृच्छन्तु। इत्युक्ते न जानामि सर्वे भवत्यः सर्वाः पठितवत्यः वा न वा इति। यदि पठितवत्यः प्रश्नाः सन्ति तर्हि अधुना वा अनन्तरं वा कदापि प्रष्टुम् अर्हन्ति। तर्हि वयम् अग्रे सरामः। अन्वयरचना इति अस्ति।
सो अन्वयरचना कथं भवति इति तत्र किञ्चित् पठामः अस्तु वा एतत् पेज् 12 मध्ये भवति तो तर्हि तत्र तत्र श्लोकः भवतु सामान्यतः श्लोकाः एव श्लोकः भवतु अथवा किमपि गद्यं गद्यं नाम श्लोकरूपेण नास्ति तत्र एवं यथा इदानीं शिशुपालवध कथां पठितवन्तः किल तत्र वाक्यानि सन्ति अनुच्छेदः गद्य भागः तथा भवतु वा यत्र कुत्रापि भवतु कदाचित् वयं तस्य अर्थः कः इति न जानीमः तन्निमित्तं तत्र अन्वयः इति वदामः तो अन्वयः इत्युक्ते किं तत्र सामान्यतया यथा अहं पूर्वमपि उक्तवान् किमपि वाक्यं भवतु कापि भाषा भवतु वाक्यं भवतु वाक्ये क्रियापदमेव राजा राजा इत्युक्ते तदेव मुख्यं भवति इति अर्थः यथा वने सिंहः राजा भवति तथा वाक्यम् इति वनम् इति चिन्तयामः वाक्यमिति वनं तत्र पदानि सन्ति प्राणिनः सन्ति तेषु पदेषु प्राणिषु क्रियापदम् एव सिंहः भवति सः एव राजा भवति तथा तथा चिन्तनीयं तर्हि श्लोकः भवतु अन्यत् किमपि गद्य कश्चित् अन्यः कश्चित् गद्यभागः भवतु तत्र सर्वत्र प्रथमं क्रियापदं किम् इति ज्ञातव्यम् क्रियापदं किमिति जानीमः तेन अन्यत् सर्वं सुलभं सामान्यतया यदा वयं क्रियापदं तत्र उदाहरणम् एकैकवाक्यं वदामः अस्तु वा यत् वाक्यं मनसि भवति तद् वाक्यं वदामः अस्तु वा वाक्ये पदत्रयम् अथवा पदचतुष्टयमेव भवतु अधिकानि पदानि मा भवन्तु अस्तु वा पदद्वयमपि मा भवतु न्यूनं भवति पदत्रयं भवतु अथवा पदचतुष्टयं भवतु तादृशानि वाक्यानि वदामः एकैकं वाक्यं वदतु यत् वाक्यं वदति मनसि तद् स्मरतु अनन्तरं पुनः तदेव वाक्यं स्वीकृत्य वयं किञ्चित् चर्चयामः तदर्थम् अस्तु वा विजया भगिनी एकं वाक्यं पदं त्रयं वा न पदत्रयं पदचतुष्टयं भवतु एकं वाक्यं वदतु किमपि वाक्यं रामः वनं गच्छति रामः वनं गच्छति इति अस्तु सम्यक् सरोजा भगिनी बालकः क्रीडाङ्गणे क्रीडति बालकः क्रीडाङ्गणे क्रीडति ज्योति वक्तुं न शक्नोति अस्तु राशिनी भगिनी ये वक्तुं न शक्नुवन्ति ते जूम् चाट् वद प्रेषयन्तु अहं पाठं पठामि अहं पाठं पठामि अहं सामान्यतया अन्यवर्गेषु अपि वदामि यदा एवम् अभ्यासः क्रियते किल यदा अभ्यासः भवति आरम्भे इत्युक्ते इदानीम् अहं बालकः वदतु तदा अहङ्कारः मास्तु इति वदामि इत्युक्ते अहम् इति उत्तमपुरुषे न वदामः अस्तु वा बालकः पाठं पठति बालकः पाठं पठति ये वक्तुं न शक्नुवन्ति चिन्ता नास्ति तत्र जूम् चाट् मध्ये वाक्यानि रोमन् स्क्रिप्ट् चिन्ता नास्ति लिखित्वा प्रेषयन्तु अस्तु वा तदपि न शक्यते चिन्ता मास्तु शक्यते चेत् तत् कुर्वन्तु चाट् मध्ये प्रेषयन्तु वाक्यम् अस्तु शीतल भगिनी सीता नृत्यालये नृत्यति सीता नृत्यालये नृत्यति उत्तमम् अस्तु विजया भगिनी भवत्याः वाक्ये क्रियापदं किं गच्छति गच्छति यदा गच्छति इति क्रियापदम् अस्ति प्रथमं तत्र प्रथमप्रश्नः कः भवति कः गच्छति इत्येव प्रश्नः तत्र ये जनाः अत्र ये सन्ति
किं तद् क्रैम् इत्यादि तेषु इत्युक्ते शोस् वा अथवा पुस्तकानि वा तादृशविषयेषु भवतीनाम् आसक्तिः वर्तते तत्र प्रथमं किं भवति यः कोऽपि भवतु कः कृतवान् इत्येव भवति किल हू डन् इट् इति अन्वयविषये अपि तदेव प्रथमं कः का इत्येव भवति हू इत्येव प्रथमं सो गच्छति कः गच्छति विजया भगिनी रामः वाक्यपूर्णवाक्यं रामः वनं गच्छति कः गच्छति रामः गच्छति गच्छति कः गच्छति रामः गच्छति तावदेव एवं वा? अनन्तरम् इदानीं रामः गच्छति तत्र वनमिति अस्ति तद् पदम् आवश्यकं सो किं कः प्रश्नः तत्र कां गच्छति तत्र प्रश्नः कः रामः रामः कुत्र गच्छति रामः कुत्र गच्छति इति प्रश्नः रामः वनं गच्छति इति भवति कदाचित् श्लोकेषु किं भवति गच्छति वनं रामः इति भवेत् तत्र गच्छति इति स्वीकरणीयं कः गच्छति रामः गच्छति रामः कुत्र गच्छति रामः वनं गच्छति इति अन्वयः भवति अस्तु वा सरोजा भगिनी भवत्याः वाक्यं किम् बालकः क्रीडाङ्गणे क्रीडति बालकः क्रीडाङ्गणे क्रीडति विजया भगिनी तत्र क्रियापदं किं क्रीडति क्रीडति प्रथमः प्रश्नः कः सरोजा भगिन्याः कृते प्रथमः प्रश्नः कः कः क्रीडति विजया भगिनी करोतु कः क्रीडति कः क्रीडति अहं करणीयं न भवती प्रश्नं पृच्छति सरोजा भगिनी अस्तु अस्तु इदानीं यथा अहम् इदानीं भवत्या सह अहं कृतवान् किल तथा भवती अस्तु अस्तु सरोजा भगिन्या सह करोति कः क्रीडति बालकः क्रीडति इदानीं क्रीडाङ्गणे इति अस्ति पदं कुत्र क्रीडति प्रश्न पूर्णप्रश्नः बालकः कुत्र क्रीडति बालकः क्रीडाङ्गणे क्रीडति इति अभवत् अस्तु वा क्रीडति कः क्रीडति बालकः क्रीडति बालकः कुत्र क्रीडति बालकः क्रीडाङ्गणे क्रीडति अस्तु अत्र केचन वक्तुं न शक्नुवन्ति राशिनी भगिनी भवत्याः वाक्यं किम् बालकः पाठं पठति बालकः पाठं पठति तत्र सरोजा भगिनी कः पठति बालकः पठति कः बालकः किं पठति बालकः पाठं पठति सम्यक् शीतल भगिनी भवत्याः वाक्यं सीता नृत्यालये नृत्यति राशिनी भगिनी प्रश्नः का नृत्यति सीता नृत्यति सीता कुत्र नृत्यति सीता नृत्यालये नृत्यति सम्यक् एवमेव ज्योति तस्याः अपि वाक्यमस्ति अनन्तरं प्रायः प्रिया भगिन्याः अपि वाक्यं स्यात् भवत्यौ एवमेव स्वयं गृहे कुर्वन्तु अथवा अन्यं कमपि सूचयन्तु एवं तत्र प्रश्नान् पृच्छन्तु इति सो प्रथमं किमस्ति क्रियापदं ग्रहीतव्यम् अनन्तरमेव एवं मन्दं मन्दं भिन्नान् प्रश्नान् पृष्ट्वा वयम् अन्वयं रचयामः तत्र अन्वयः कः इति पूर्वम् अहं पृष्टवान् आसम् तत्र क्रियापदं तत्र एति इति क्रियापदम् इङ् इति इङ्गेव स्यात् इति धातुः इङ् इति धातुः एति इति क्रियापदम् अनु एति अन्वेति इति भवति अन्वेति इति इत्युक्ते अन्वेति इति अन्वयः इति अर्थः इत्युक्ते वाक्ये क्रियापदमेव मुख्यं क्रियापदं
अन्यानि पदानि अनुसरन्ति तदर्थमेव तत्र अन्वयः इति वदामः। तदर्थमेव क्रियापदं बहु मुख्यं भवति। अनुयेति अन्वेति अन्वेति इति अन्वयः इति। अस्तु, तर्हि अत्र केचन विषयाः सन्ति, एते तत्र दत्तवन्तः, तान् विषयान् वयं पठामः, तेन वयम् अवगच्छामः। अस्तु वा? तत्र प्रथमं किमस्ति? प्रथमांशः क्रियापदं किम् इति जानन्तु इति अस्ति। पेज् 12 आङ्ग्लभाषया अस्ति, परन्तु संस्कृतेन वयं पठामः। अहम् उक्तवान् किल, आङ्ग्लभाषया अत्र स्यात्, वयं यदा पठामः संस्कृतेन पठामः। सो प्रथमांशः किमस्ति? क्रियापदं किम् इति प्रथमं तत्र चिन्वन्तु, अथवा तत् पदं प्रथमं गृह्णन्तु इति। तदनन्तरं तत्र पेज् नम्बर् 12 पुटसङ्ख्या 12 अन्वयरचना इति षष्ठः अंशः। तत् तस्मिन् शीर्षके प्रथमः बिन्दुः तत्र क्रियापदं 1 इति अस्ति किल, तत्र 6.1 इति चिन्तयतु। 6.1 पेज् 12 प्रथमं क्रियापदं किम् इति ज्ञातव्यं। तदनन्तरं तत्र यथा योग्यं कः का अथवा किम् इति, परन्तु प्रथमाविभक्तौ। तत्र किमर्थं प्रथमाविभक्तौ इति तत्र सूचितवन्तः। किम् इति अस्ति, किमिति प्रथमाविभक्तौ अपि भवति, द्वितीयाविभक्तौ अपि भवति। कदाचित् अस्माकं भ्रमः भवति, तदर्थमेव तत्र सूचितवन्तः सन्ति। कः का इति तु वयं जानीमः, प्रथमाविभक्तौ भवति भवतः इति। किम् इति तत्र सूचितवन्तः सन्ति प्रथमाविभक्तौ इति। तेन कः करोति, कापि क्रिया भवतु, तां क्रियां कः करोति इति तत्र कर्तृपदम् इति वदामः। तद् वयम् अनन्तरं किं भवति? कर्मपदं। तत्र कदाचित् भवति, कदाचित् न भवति। कदाचित् भवितुम् अर्हति, परन्तु न भवति। भवितुम् अर्हति, अस्ति अस्ति इत्युक्ते भवितुम् अर्हति इत्येव। कदाचित् भवितुम् अर्हति। उदाहरणं तत्र बालकः पठति, बालकः विद्यालये पठति इति वदामः। सो पठति इति सकर्मकधातुः। तत्र पुस्तकमिति भवितुम् अर्हति, परन्तु पुस्तकमिति न वदामः कदाचित्। इत्युक्ते भवितुम् अर्हति परन्तु नास्ति इति अर्थः तत्र, तावदेव। कर्मपदं तत्र अस्ति, तद् तत्र योजयामः। सामान्यतया कर्मपदं कर्तरिप्रयोगः अस्ति, कर्मपदं द्वितीयाविभक्तौ भवति। तर्हि उदाहरणं अत्र उदाहरणं किम् अस्ति? रामः विद्यालयं गच्छति। गच्छति इति क्रियापदं। कः गच्छति? कः गच्छति? रामः गच्छति। भवत्यः सर्वाः म्यूट् मध्ये सन्ति। अस्तु, चिन्ता नास्ति। रामः गच्छति। रामः कुत्र गच्छति? विद्यालये गच्छति। रामः विद्यालयं गच्छति। रामः विद्यालयं गच्छति। अस्तु वा? तद् तेन किं जातं? क्रियापदं कर्तृपदं मध्ये कर्मपदमपि योजितवन्तः। एकरीत्या एतदेव मूलं वाक्यं भवति कुत्रापि। अनन्तरं तत्र अन्यानि पदानि योजयामः किल, तानि सर्वाणि पदानि एकरीत्या मसालापदानि भवन्ति। यथा चायं मसाला चायम् इति वदामः किल, तथा चायं नाम मुख्यं यदस्ति तत्र चायचूर्णं, प्रायः शर्करा, जलं, अनन्तरं दुग्धम्, एतत् सर्वं चायम् इति चिन्तयामः। अनन्तरं तत्र एला, आद्रकम् इत्यादिकं योजयामः किल, तत् सर्वं भवति मसाला। तथा क्रियापदं कर्तृपदं कर्मपदं पदत्रयं मुख्यम्। अनन्तरं यत्किमपि
अन्यानि पदानि सन्ति योजयामः मसाला इति उदाहरणम् अत्र बालकः गच्छति इति अत्र किमस्ति तत्र कर्तृपदम् अथवा कर्मपदं कर्तृपद अथवा कर्मपद किमपि भवतु तत्र द्विवचने वा बहुवचने वा भवति चेत् तदनुगुणं तत्र वयं प्रश्नं पृच्छामः इत्यपि अस्ति तत्र अनन्तरं कः गच्छति रामः तत्र कं गच्छति इत्येव अस्ति तत्र कुत्र गच्छति अपि सम्यक् कं गच्छति अपि सम्यक् एव तत्र कं गच्छति नाम किमपि स्थानमस्ति तत्र गच्छति इति अर्थः विद्यालयः विद्यालयं गच्छति इति भवति अस्तु वा तत्र बालकः फलं खादति तत्र किं खादति इति वदामः पृच्छामः सः वृक्षौ पश्यति वृक्षौ इति द्विवचने अस्ति तदर्थमेव कौ पश्यति इति we are now on page 13 महोदय अत्र कं गच्छति अस्ति खलु विद्यालयं सो किं खादति तत्रापि कं खादति इति वक्तुं शक्यते वा न शक्यते किमर्थम् इत्युक्ते तत्र फलम् इति नपुंसकलिङ्गे अस्ति कम् इति पुल्लिङ्गे भवति उदाहरणं तत्र इदानीम् एवं चिन्तयामः तत्र रोटिका इति चिन्तयामः उदाहरणं रोटिकां खादति तत्र कां खादति परन्तु किं खादति अपि सम्यक् एव खलु तत्र एकः अहं सामान्यतया वदामि मम वर्गेषु पुरुषः भवति महिला भवति तत्र कः का इति भवतु तस्य रूपाणि भवन्ति इत्युक्ते कं केन इत्यादि रूपाणि अथवा का कां कया कस्यै इत्यादि रूपाणि स्त्रीलिङ्गे तत्र भवति वस्तु भवति इत्युक्ते पुरुषः नास्ति महिला अन्यत् किमपि यत्किमपि भवतु तत्र लेखनी इति भवतु नदी इति भवतु यत्किमपि भवतु तत्र तु किम् इत्येव भवतु चिन्ता नास्ति वस्तु भवति चेत् किम् एव चिन्ता नास्ति सो तथा भवति चेत् उदाहरणम् अत्र विद्यालयं गच्छति इति अस्ति कं गच्छति सम्यक् एव तत्र वयं जानीमः स्थानं विद्यालयः इति स्थानं कुत्र सम्यक् एव रामः कुत्र गच्छति अथवा बालकः कुत्र गच्छति बालकः विद्यालयं गच्छति अनन्तरम् अत्र उदाहरणं रोटिका भवतु अथवा फलं भवतु अथवा गुडः गुडं खादति गुडः इति तत्र पुल्लिङ्गे भवति शर्करा इति स्त्रीलिङ्गे भवति मधु इति नपुंसकलिङ्गे भवति बालकः खादति बालकः गुडं खादति बालकः किं खादति बालकः गुडं खादति बालकः खादति बालकः शर्करां खादति बालकः किं खादति बालकः शर्करां खादति बालकः खादति मधु सामान्यतया मधु न खादति सः पिबति एकरीत्या भवतु न खादति इत्येव वदामः बालकः खादति बालकः मधु खादति बालकः किं खादति बालकः मधु खादति अत्र अहं किं कृतवान् गुडः इति पुल्लिङ्गे अस्ति शर्करा इति स्त्रीलिङ्गे अस्ति मधु इति नपुंसकलिङ्गे अस्ति परन्तु वस्तु अस्ति सर्वत्र किं किम् इत्येव पृष्टवान् चिन्ता नास्ति अस्तु परन्तु परीक्षा मध्ये अपि तथा एव कर्तुं शक्यते चिन्ता नास्ति चिन्ता नास्ति अस्तु तर्हि द्विवचने भवति इति चिन्तयामः तदनुगुणं द्विवचनस्य प्रयोगः उदाहरणं
अत्र तु तत्र वृक्षौ पश्यति कौ पश्यति इति प्रश्नः। वृक्षौ पश्यति इति तत्र 13 पेज् नम्बर् 13। परन्तु तत् कर्मपदं तथा भवति, परन्तु कर्तृपदम् अपि द्विवचने अस्ति। उदाहरणं वृषभौ भारं वहतः। वहतः इति द्विवचने अस्ति क्रियापदं। तर्हि प्रश्नः एव कौ वहतः, वृषभौ वहतः इति तत्र भवति। वृषभौ इति कर्तृपदं द्विवचने अस्ति। वृषभौ कं वहतः, वृषभौ भारं वहतः इति अत्र किं वहतः अपि सम्यक् एव। सम्यक् एव। अस्तु। भारं भगिनी, भारः पुल्लिङ्गपदं वा महोदय? भारः भारः इति पुल्लिङ्गं। जनाः कार्यं कुर्वन्ति। जनाः इति बहुवचने अस्ति, तदर्थमेव के कुर्वन्ति, जनाः कुर्वन्ति। जनाः किं कुर्वन्ति? जनाः कार्यं कुर्वन्ति इति भवति। अध्यापिका इति तत्र अध्यापिका इति स्त्रीलिङ्गे अस्ति। छात्रान् इति पुल्लिङ्गे बहुवचने अस्ति। तर्हि का बोधयति? अध्यापिका बोधयति। अध्यापिका कान् बोधयति? अध्यापिका छात्रान् बोधयति। महोदय एकः प्रश्नः। भारम् अस्ति किल, भारं भवान् उक्तवान् द्वितीया विभक्ति अस्ति, परन्तु यदि अहं न जानामि भारम् अपि नपुंसकलिङ्गपदं, यदि नूतनछात्रः पृच्छति भारं नपुंसकलिङ्गं किं कारणं न अस्ति इति किम् उत्तरं दद्मः? प्रथमं तु तत्र किमस्ति, इदानीं किमस्ति, शिक्षास्तरः। शिक्षास्तरे भवद्भिः ज्ञातव्यं भारः इति पुल्लिङ्गे इति। तत्र न जानन्ति कोशः द्रष्टव्यः। प्राथमिकस्तरे चिन्ता न करणीया। तत्र भारः रामः तावदेव। तत्र अन्यत् किमपि बहु विश्लेषणं न आवश्यकम्। दीर्घः उत्तरं न दातव्यं। न दातव्यम्। प्रथमं सः पठतु, अनन्तरं दीर्घम् उत्तरम्। तर्हि अध्यापिका छात्रान् बोधयति अभवत्। अनन्तरं धनिकः धेनुं हस्तेन निर्धनाय गोष्ठात् गङ्गातीरे ददाति इति एकं दीर्घं वाक्यमस्ति। धनिकः धेनुं हस्तेन निर्धनाय गोष्ठात् गङ्गातीरे ददाति इति अस्ति। अत्र क्रियापदं किम्? ददाति। ददाति इति क्रियापदं। तो तर्हि ददाति इति क्रियापदं। प्रथमप्रश्नः कः? कः ददाति इत्येव प्रथमप्रश्नः। कः ददाति? धनिकः ददाति। धनिकः इदानीं धेनुं ददाति सः। कां ददाति, किं ददाति अपि सम्यक् एव। परन्तु अत्र तु पुस्तके यथा अस्ति तथैव पठामः। धनिकः कां ददाति, धनिकः धेनुं ददाति। धनिकः तत्र महाप्राण ध, धेनुः ध महाप्राण, ददाति दकारद्वयमपि अल्पप्राणे अस्ति। अस्तु। अनन्तरं भवति कथं ददाति इति, केन ददाति इति। केन ददाति, कथं ददाति, द्वयमपि सम्यक्। केन ददाति? हस्तेन ददाति। धनिकः धेनुं हस्तेन ददाति। हस्तेन इत्युक्ते सः एवं स्वीकृत्य न ददाति, तत्र हस्तान्तरं भवति इति तत्र। अनन्तरम् अन्य कोऽपि जनः अस्ति, सः जनः स्वीकरोति। यस्मै ददाति, तदर्थमेव कस्मै ददाति इति। धनिकः धेनुं हस्तेन कस्मै ददाति इति प्रश्नः। उत्तरं धनिकः धेनुं हस्तेन निर्धनाय, चतुर्थी, कस्मै इति चतुर्थी,
निर्धनाय इति चतुर्थी विभक्ति ददाति इति। अनन्तरं सा धेनुः अन्यत्र कुत्रचित् आसीत् पूर्वम्, इदानीं तु हस्तान्तरं कृतं, ततः इदानीं निर्धनस्य हस्ते अस्ति सा धेनुः, परन्तु पूर्वं कुत्रचित् आसीत्। कुत्रचित् आसीत् गोष्ठं, गोष्ठः इति वदामि, इत्युक्ते यत्र धेनवः भवन्ति तत्र तद् स्थानं प्रायः चिन्तयामि गोष्ठः स्यात्, पुल्लिङ्गे स्यात्। गोशालया गोशाला तदेव गोष्ठ इति वदामः, तदर्थमेव गोष्ठी इति आगतम्। तर्हि तत्र गोष्ठी अपि पुल्लिङ्गशब्दं खलु महोदय? गोष्ठिः। गोष्ठी इति स्त्रीलिङ्गशब्दः। ओ अस्तु। गोष्ठी इति समीक्षा गोष्ठी इदानीं भवतां स्थानेषु भवन्ति किल, स्थानीय समीक्षा गोष्ठी। गोष्ठी इति स्त्रीलिङ्गे ईकारान्तः, जानकी इव। परन्तु गोष्ठी स्त्रीलिङ्गे अस्ति चेत् गोष्ठात् किमर्थं भवति? भगिनी तत् भिन्नं पदं भिन्नम्, एतत् पदं भिन्नम्। अत्र तु गोष्ठं नाम यत्र गावः सन्ति, धेनवः सन्ति, अस्तु वा। गोष्ठी इति यत् अहं वदामि तद् भिन्नं, तत्र चर्चादिकं शास्त्रपठनम् इत्यादिकं भवति, तद् भिन्नम्। ओके, अस्तु महोदय। अस्तु, तत्र आसीत् धेनुः। गोष्ठः इत्युक्ते गोशाला अस्ति। गोशालाय सत्यं। धनिकः धेनुं हस्तेन निर्धनाय कुतः ददाति तत्र, अथवा कस्मात् ददाति। पञ्चमी तत्र किं भवति? धनिकः धेनुं हस्तेन निर्धनाय गोष्ठात् ददाति। अनन्तरं कुत्र ददाति इति भवति। अत्र तु कुत्र इत्येव अस्ति, सप्तमी अर्थे। धनिकः धेनुं हस्तेन निर्धनाय गोष्ठात् कुत्र ददाति इति प्रश्नः। उत्तरं भवति धनिकः धेनुं हस्तेन निर्धनाय गोष्ठात् गङ्गातीरे ददाति इति भवति। अस्तु, सो तत्र अन्यानि पदानि कर्तृपदं कर्मपदं च विहाय तृतीयविभक्तौ एकं पदमासीत् हस्तेन इति, चतुर्थीविभक्तौ एकं पदमासीत् निर्धनाय इति, पञ्चमी विभक्तौ एकं पदमासीत्, किमासीत् पञ्चमी विभक्तौ? गोष्ठात् इति आसीत्। सप्तमी विभक्तौ एकं पदमासीत्, किं पदं? गङ्गातीरे। अस्तु, तथैव पेज् नम्बर् 14 सप्तमम् उदाहरणम्। उत्तमः बालकः बहुमूल्यां लेखनीं क्रीतवान् इति अस्ति। सो अत्र तु क्रीतवान् इत्येव क्रियापदं तत्र अस्माकं। क्रीतवान्, कः क्रीतवान्? बालकः क्रीतवान्। बालकः क्रीतवान्। कीदृशः बालकः क्रीतवान्? उत्तमः बालकः। उत्तमः बालकः क्रीतवान्। उत्तमः बालकः किं क्रीतवान्? लेखनी। उत्तमः बालकः लेखनी। तत्र लेखनीम् इति अस्ति, तदर्थमेव काम् अपि भवति, किम् अपि भवति। यथा अहम् उक्तवान्, वस्तु अस्ति, किम् अपि सम्यक् एव, चिन्ता नास्ति। उत्तमः बालकः लेखनीं क्रीतवान्। तत्र बहुमूल्याम् इति अस्ति, तद् विशेषणं भवति, मूल्यवत् अस्ति। मूल्या लेखनी, बहुमूल्या लेखनी। तर्हि तत्र कीदृशीम् इति भवति। पूर्वं आसीत् कीदृशः बालकः, किमर्थम् इत्युक्ते प्रथमाविभक्तौ तदपेक्षितम् आसीत् पदम्। अत्र तु कीदृशीं लेखनीम् इति भवति। उत्तमः बालकः कीदृशीं लेखनीं क्रीतवान्? उत्तमः बालकः बहुमूल्यां लेखनीं महोदय, अत्र
क्रीतवान् भूतकृदन्त अपि क्रियापदमिव स्वीकुर्मः वा? सत्यं सत्यं सत्यम् आम् हम्म, एकरीत्या तदपि विशेषणं भवति क्रीतवान् उत्तमः बालकः बहुमूल्यां लेखनीं क्रीतवान् इति तत्र योजयित्वा उत्तमः बालकः अस्ति अथवा आसीत् किमपि वदामः अस्तु मीन् अर्थः तथा भवति इति वदामि अस्तु तर्हि अष्टमः इदानीं एतद् वयं केवलं अन्यत् किमपि मा पठन्तु भवन्तः किं कुर्वन्ति इदानीं तत्र मम समीपे अत्र सम्यक् नास्ति एकक्षणं प्राप्तं भवन्तः किं कुर्वन्तु केवलम् एवं कुर्वन्तु तत्र केवलं वाक्यमेव भवन्तः पश्यन्ति अधः यदस्ति मा पश्यन्ति तथा कुर्वन्तु अस्तु वा कुर्वन्तु बालकः पाठं पठित्वा शीघ्रं विद्यालयम् अगच्छत् इति अस्ति क्रिया विजया भगिनी क्रियापदं किम् अगच्छत् अगच्छत् सरोजा भगिनी प्रथम प्रश्नः कः कः अगच्छत् कः अगच्छत् राशिनी भगिनी उत्तरं किम् बालकः अगच्छत् श्रीधर भगिनी तत्र पाठम् इति अस्ति कर्मपदं तत्र प्रश्नः कः प्रश्नः तु किं परन्तु अत्र अगच्छत् पाठं किं कृत्वा क्षम्यतां मम दोषः अहं सम्यक् न पठितवान् विद्यालयम् इति कर्मपदं तत्र भगिनी शीतल भगिनी विद्यालयं कुत्र बालकः कुत्र अगच्छत् कुत्र अगच्छत् अथवा यथा पूर्वं सूचितवन्तः कम् अगच्छत् अपि सम्यक् बालकः विद्यालयं क्षम्यताम् अहमेव उत्तरं वदामि बालकः विद्यालयम् अगच्छत् इदानीं किं जातं तत्र बालकः इति पदम् आगतम् अन्वये विद्यालयम् इति पदम् आगतम् अगच्छत् इति पदम् आगतम् इदानीं तत्र शीघ्रम् इति पदं योजयामः तत्र शीघ्रम् इति भवति चेत् सामान्यतया कथम् इति प्रश्नः भवति विजया भगिनी प्रश्नः कः कं तत् अभवत् किल कम् अगच्छत् एकक्षणम् इदानीं तु वाक्यं किमस्ति इदानीं बालकः विद्यालयम् अगच्छत् इति वाक्यं प्राप्तम् इदानीं बालकः विद्यालयम् अगच्छत् इति अस्ति तत्र शीघ्रम् इति योजनीयम् अस्माभिः तद् योजयितुं कः प्रश्नः कथं प्रश्नः कः बालकः कथम् आगच्छत् बालकः विद्यालयं कथम् अगच्छत् तत्र तु शीघ्रम् अगच्छत् सामान्यतया शीघ्रम् इत्यादीनि पदानि यानि सन्ति अव्ययानि तानि क्रियाविशेषणानि भवन्ति इत्युक्ते या कापि क्रिया भवतु सा क्रिया कथं क्रियते क्रियायाः विशेषणं भवति तत्र एकरीत्या दे क्वालिफै द आक्षन् तदर्थमेव क्रियाविशेषणमिति वदामः अस्तु वा सो शीघ्रमिति क्रियाविशेषणं क्रियापदस्य सामान्यतया क्रियापदं यद् भवति तत् पूर्वं वदामः मीन् अन्यत्रापि योजितुं शक्नुमः परन्तु प्रश्नः यदा भवति बालकः विद्यालयं कथम् अगच्छत् अथवा कथं विद्यालयम् आगच्छत् अपि सम्यक् एव चिन्ता नास्ति परन्तु आरम्भसमये इत्युक्ते अभ्याससमये क्रियाविशेषणं क्रियापदेन सह भवतु इति अस्माकं मनसि भवतु तदर्थमेव क्रियापदस्य पूर्वं कथमिति योजयामः प्रश्नं पृच्छामः अस्तु वा बालकः विद्यालयं कथम् अगच्छत् बालकः विद्यालयं शीघ्रम् अगच्छत् इदानीं तद् अवगतवन्तः
इदानीं शीघ्रम् इति अनन्तरं विद्यालयं यथा वाक्ये अस्ति तथा योजयामि। हा इदानीं तत्र सरोजा भगिनी पठित्वा इति योजनीयं। तत्र कः प्रश्नः? बालकः किं कृत्वा शीघ्रं विद्यालयम् अगच्छत्? रोशनी भगिनी प्रश्नः उत्तरं किम्? बालकः पाठं पठित्वा किं कृत्वा इति अस्ति, पठित्वा एव। पठित्वा किं कृत्वा पठित्वा शीघ्रं विद्यालयम् अगच्छत्। शीतल भगिनी महोदय अत्र क्षम्यताम्, अत्र कदा प्रश्नः सम्यक् वा? न, कदा इति भिन्नं। कदा पठित्वा इत्युक्ते किं? त्वान्तम् इत्युक्ते किं? त्वान्तम् इत्युक्ते किं? पठित्वा गत्वा इत्युक्ते किम्? इत्युक्ते सा क्रिया समाप्ता। अस्तु वा? अनन्तरमेव सः तत् करोति। परन्तु कदा इति पृच्छति चेत् समक्षणं तस्मिन् समये इति भवति। पठनानन्तरं करोमि। कदा करोमि? पठनानन्तरं करोमि। परन्तु पठनं समाप्तं। पठनानन्तरम् इति वदति इत्युक्ते किं? प्रथमं भवती पठनं करोति, भवती पठति प्रथमम्, अनन्तरं करोति। तदर्थं कदा इति तत्र प्रश्नः न भवति। अत्र तत्तु किं कृत्वा इत्येव वक्तव्यम्। अस्तु, इदानीं पाठम् इति अस्ति, कथं योजयामः? कः प्रश्नः शीतल भगिनी? बालकः किं कृत्वा शीघ्रं विद्यालयम् अगच्छत्? बालकः किं पठित्वा शीघ्रं विद्यालयम् अगच्छत्? किं पठित्वा अथवा कं पठित्वा? किमर्थं पाठः इति पुल्लिङ्गे भवति, परन्तु किं पठित्वा तदर्थमेव अत्र अहं वदामि पुरुषेतर महिलेतर पदम् अस्ति चेत्, इत्युक्ते सूचके पुरुष अथवा महिला सूचकेतर पदं सूचकपदेतर पदम् अस्ति चेत् किम् इति सम्यक्। ओके, सो बालकः कं पठित्वा शीघ्रं विद्यालयम् अगच्छत्, अथवा बालकः किं पठित्वा शीघ्रं विद्यालयम् अगच्छत्। बालकः पाठं पठित्वा शीघ्रं विद्यालयम् अगच्छत् इति। अस्तु वा? महोदय एकः प्रश्नः अस्ति, तत्र शीघ्रं क्रियाविशेषणम् अस्ति, तर्हि तदर्थमेव वयं न पृच्छामः अत्र कीदृशम् इति न आवश्यकं, तत्र कथमेव आवश्यकम्। किं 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 कीदृशम् उपयोगं न कृतवन्तः खलु? तत्र कथम् आगच्छति, कथम् आगच्छता, शीघ्रम् आगच्छता, तत्र शीघ्रं क्रियाविशेषणं, कर्तृपदस्य विशेषणं नास्ति, तदर्थमेव वा कथम् आगच्छति? सत्यं सत्यं सत्यं, क्रिया शीघ्रम् इति तथैव, कीदृशम् इति तत्र न भवति, न भवति। शीतल भगिनी भवत्याः प्रश्नः कः? किमपि नास्ति महोदय। अस्तु अस्तु अस्तु, तर्हि कृपया भवन्तः तत्र परोपकाराय फलन्ति वृक्षाः, तत्र एकं सुभाषितमस्ति पेज् 15 मध्ये। परोपकाराय फलन्ति वृक्षाः, परोपकाराय वहन्ति नद्यः, परोपकाराय दुहन्ति गावः, परोपकारार्थमिदं शरीरम् इति किञ्चन सुभाषितमस्ति। भवन्तः तत् सुभाषितं स्वीकृत्य अदृष्ट्वा, नाट् लुक् हियर्, भवन्तः एव अन्वय रचनां कुर्वन्तु। अस्तु वा? तथैव एकः प्रश्नः, भवान् किञ्चन किमर्थम् उपयोगं कृतवान्? किञ्चन सुभाषितमस्ति इति। सत्यं, किञ्चन सुभाषितमस्ति। किमर्थं किञ्चन? सुभाषितमिति नपुंसकलिङ्गे अस्ति, तदर्थं किम् इति नपुंसकलिङ्गे भवति।
तत्र चन इति योजितवान्। संस्कृतभाषायां सामान्यतया वयम् एकं सुभाषितं न वदामः। किञ्चन सुभाषितं, किञ्चित् सुभाषितं, कश्चित् जनः, काचित् महिला इत्येव वदामः। अस्तु महोदय, धन्यवादः। आङ्ग्लभाषया अन्यभाषया there was a man इति वदामः। वयं तु कश्चित् पुरुषः इति संस्कृतेन वदामः। So There was a there was village. some man. There was some man. That is the peculiarity of the language, right? When you translate, it looks like some man, but in essence, it basically means there are so many men. Among them, one was there. It gives the same meaning as when you translate it. For example, Kashchit Gramaha iti vadamah. In English, the translation, proper translation is there was a village iti. In English, that's what you write. There was a village. But in Sanskritam, you don't write Ekaha Gramaha Asit iti na likhamaha. Kashchit Gramaha Asit eva likhamaha. So when we say Kashchit Gramaha Asit, it in English it means not literally. What is it called? The proper way, the way it is written in English, there was a village. Avagatam? परन्तु अत्र कथायां तु एकः ग्रामः एकं वनम् अस्ति तथा एव भवति खलु? कदाचित् भवति तद् दोषाय तथा न भवेत्। तत्र दोषः। मीन् वयं प्रारम्भिकस्तरे उदाहरणं प्राथमिकसम्भाषणशिबिरं तत्र कथां वदामः, काकस्य कथां वदामः। तत्र तु कश्चित् काकः इति न वदामः, एकः काकः अस्ति इति वदामः। तत्र ते अवगच्छन्तु इति तावदेव। अस्तु, भवती एकः काकः अस्ति इति शिक्षास्तरे लिखति। ओ एवं वा, अहं न जानामि तत्। सो चित्तचना तु सम्यक् समानार्थकमेव। चित्त अपि उपयोगं चना अपि समानार्थकं। यथा चनाञ्चोले द्वयमपि समानं। अस्तु, सो तर्हि परोपकाराय इति सुभाषितं, किञ्चन सुभाषितं। व्यासं वसिष्ठनप्तारं एतत् पेज् नम्बर् 17। तत्र अन्यः एकः श्लोकः अस्ति। महोदय क्षम्यताम्, इतोपि एकः प्रश्नः। सो किञ्चन सुभाषितम् इति भवान् उक्तवान् खलु, किञ्चित् सुभाषितम् अपि वक्तुं शक्यते वा? आम्, किञ्चित्। आम्, शक्यते, समानम्। अस्तु महोदय, धन्यवादः। अहं किमर्थं किञ्चित् न वदामि इत्युक्ते तत्र एकं पदमस्ति, किञ्चित् अपि एकं पदमस्ति, अव्ययम् अस्ति तद् पदं किञ्चित् इत्युक्ते स्वल्पमिति अर्थः। सो तदर्थमेव यदा अहं सामान्यसम्भाषणे एकम् इति अर्थे किञ्चित् इति न वदामि कदापि, किञ्चन इत्येव वदामि। तेन जनाः मम मनसि अपि तथा स्यात्, जनाः अपि अवगच्छेयुः इति। किञ्चित् इति यदा उदाहरणं कुत्रचित् गच्छामि, विजया भगिन्याः गृहं गच्छामि, सा किमपि परिवेशयति, किञ्चित् एव ददातु भगिनी इति वदामि तत्र। अस्तु वा महोदय? किञ्चन सर्टेन् सम् तद् भिन्नं। केचन इत्युक्ते तत् पुल्लिङ्गे भवति किल। कः कौ के इति अस्ति, तत्र किम् इत्येव शब्दः मकारान्तः पुल्लिङ्गः, किं शब्दः, कः कौके, कं कौकान्, केन काभ्यां कैः इति रूपाणि भवन्ति। तथैव मकारान्तः स्त्रीलिङ्गः, किं शब्दः, का केकाः, कां केकाः, कया काभ्यां काभिः इति रूपाणि स्त्रीलिङ्गरूपाणि। तथैव मकारान्तः नपुंसकलिङ्गः, किं शब्दः पुनः, किं केकानि, किं केकानि,
केन काभ्यां कैः इति पुनः तत्र रूपाणि शब्दः तु एकः एव तत्र किम् इति त्रिषु लिङ्गेषु अपि भवति तथा रूपाणि भवन्ति तेषाम् अस्तु तत्र वयं किं कुर्मः चित् अथवा चन योजयितुं शक्नुमः कथम् उदाहरणं कश्चित् कौचित् केचित् अथवा कञ्चन कश्चन कौचन केचन अपि भवति अस्तु वा तद् पुल्लिङ्गे तथैव काचित् केचित् काश्चित् इति स्त्रीलिङ्गे अथवा काचन केचन काश्चन इति पुनः चन योजयामः स्त्रीलिङ्गे तथैव किमपि किं के कानि इति किञ्चित् केचित् कानिचित् अथवा किञ्चन केचन कानिचन इति भवति अवगतं भवन्तः किं कुर्वन्तु किं शब्दस्य रूपाणि स्वीकृत्य अहं पूर्वं प्रेषितवान् किल भवतां कृते अष्टाध्यायी.com तत्र प्राप्तवन्तः किल वेब्सैट् तत्र गत्वा तत्र किम् इति लिखन्तु तदागच्छति भवन्तः जानन्ति किल तत्र किं कुर्वन्तु उदाहरणं दर्शयामि शीघ्रं तेन भवन्तः अवगच्छन्ति शब्दपाठः अत्र किं भवति अत्र किं कृतवान् अहं द्रष्टुं शक्नुवन्ति भवन्तः भवत्यः आं महोदय किम् इति अत्र योजितवान् धातु शब्दपाठे यु हेव् टु सेलेक्ट् दट् पर्टिक्युलर् थिङ्ग् शब्दपाठः इति अत्र तु एवमस्ति किम् इति तत्र लिखितवान् किं मकारान्त पुल्लिङ्गः मकारान्त स्त्रीलिङ्गः मकारान्त नपुंसकलिङ्गः उदाहरणं पुल्लिङ्गे यदि स्वीकुर्मः एवं तत्र सूचयति कः कौके कौ कौकान् इत्यादिकम् अत्र किं कुर्वन्तु चित् इति योजयन्तु कश्चित् कौचित् केचित् कञ्चित् कौचित् कांश्चित् अत्र तु कश्चित् किं वदामः तत्र कश्चित् व्याकरणविशेषः तत्र कांश्चित् सन्धिविशेषः भवति कांश्चित् इति कांश्चित् इति भवति कांश्चित् केनचित् काभ्यांश्चित् कैश्चित् कस्मैश्चित् काभ्यांश्चित् केभ्यश्चित् तथैव चनापि कश्चन कौचन केचन तथैव भवत्यः तत्र पुल्लिङ्ग शब्दरूपाणि इत्युक्ते पुल्लिङ्ग अभवत् स्त्रीलिङ्ग शब्दरूपाणि का के काः अथवा नपुंसकलिङ्ग शब्दरूपाणि किं के कानि स्वीकृत्य एकवारं मा लिखन्तु तत्र भवत्यः जानन्ति किल तत्र अष्टाध्यायी अहं पूर्वं प्रेषितवान् पुनः एकवारं प्रेषयामि तत्र इदानीं तत्र जूम् चाट् मध्ये योजितवान् पुनः अष्टाध्यायी.com तत्र गच्छन्तु तत्र गत्वा शब्दपाठः तत्र सर्च् कुर्वन्ति चेत् आगच्छति अनन्तरं रूपाणि पश्यन्तु तथैव यत्किमपि पदं भवतु भवत्यः तद् रूपाणि कानि इत्यादिकं ज्ञातुम् इच्छन्ति अष्टाध्यायी.com अस्तु तर्हि प्रथमवर्गस्य गृहपाठं भवान् दत्तवान् एतदेव महोदय पुनः करोतु तर्हि कृतवती पुनः करोतु न कृतवती करोतु पेज् 17 मध्ये तत्र एवं
व्यासस्य विषये अस्ति। एषः श्लोकः अस्माभिः सर्वैः ज्ञातव्यः। व्यासं वसिष्ठनप्तारं शक्तेः पौत्रमकल्मषं पराशरात्मजं वन्दे शुकतातं तपोनिधिमिति। उत्तमः श्लोकः। अस्माभिः सर्वैः एषः श्लोकः कण्ठस्थीकरणीयः। तत्र व्यासः कः इति एकरीत्या व्यासस्य तत्र तस्य लीनेज् इति वदामः ज्ञातुं शक्नुमः। व्यासः वसिष्ठनप्तारः सः, शक्तेः पौत्रः सः, पराशरात्मजः इत्युक्ते पराशरः तस्य पिता तत्र। अनन्तरं शुकतातः सः। शुकतातः इत्युक्ते शुकः तस्य पुत्रः तत्। तो एवं तातः इत्युक्ते जनकः खलु? जनकः तदेव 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 इत्युक्ते व्यासः शुकस्य तातः। अस्तु। सो भवन्तः किं कुर्वन्तु, लीनेज् लिखन्तु तस्य। अनन्तरं न केवलं तद् एतदपि तत्र अन्वयमपि कुर्वन्तु। वन्दे, वन्दे इति अस्ति। हा, क्रियापदं क्षम्यताम्, अहमेव उक्तवान्। क्रियापदं किं? वन्दे इति अस्ति। तत्र प्रश्नः कः? वितौट् लुकिङ्ग् इट्, डोण्ट् लुक् अट् द बुक्, लुक् अट् मी। कं वन्दे, Kam vande. कं कः वन्दे, वन्दे, कः वन्दते इति। हा, एतत् अत्र चिन्तयन्तु। यद्यपि उत्तमपुरुषे तत् अस्ति वन्दे इति, परन्तु प्रश्नः तु प्रथमपुरुषे भवति। वन्दते, कः वन्दते इति प्रथमप्रश्नः। कः वन्दते? उत्तरं भवति अहं वन्दे इति। अवगतम्? Aham vande. प्रश्नः तु कः वन्दे इति न भवति। तत्र अत्र तु न सूचितं, परन्तु यदा प्रश्नः भवति सर्वदा प्रथमपुरुषे भवति। कः वन्दते इति। उत्तरम् अहं वन्दे इति भवति। तदनन्तरं प्रथमपुरुषे उत्तमपुरुषे एव भवति। अहं वन्दे, अहं कं वन्दे? अहं व्यासं वन्दे। अनन्तरम् अन्यानि पदानि योजयामि। अस्तु। कृपया भवत्यः अस्मिन् सप्ताहे परोपकाराय फलन्ति वृक्षाः इति सुभाषितं, व्यासं वसिष्ठनप्तारम् इति श्लोकञ्च श्लोकः, एतद्वयस्य अन्वयं without looking, it's already there, I know, but without looking भवत्यः कुर्वन्तु। तद् कृत्वा तत्र सप्तम अंशः भवति व्यञ्जनसन्धयः इति। व्यञ्जनसन्धिविषये अस्ति। जानामि अत्र भवत्यः प्रायः सन्धिविषये किञ्चित् जानीयुः अथवा न स्मरन्ति इत्यादिकं। वयं किं कुर्मः, किञ्चित् सन्धिविषये अग्रिमसप्ताहे आरम्भतः, सन्धिः इत्युक्ते किं, तत्र स्वरसन्धयः, स्वरसन्धीनां विषये किञ्चित् जानीमः। अनन्तरं व्यञ्जनसन्धिविषये पठितुम् आरभामहे। अस्तु वा? मूलतया तत्र सन्धित्रयमेव, स्वरसन्धिः, व्यञ्जनसन्धिः, विसर्गसन्धिः इति। मीन् अन्ये प्रकाराः अपि सन्ति, प्रकृतिभावः इत्यादिकं, परन्तु मूलतया एते त्रयः। स्वरसन्धिः, स्वरसन्धिः इत्युक्ते तत्र सन्धिः इत्युक्ते अक्षरद्वयम् अपेक्षितम्, अक्षरद्वयं। तत्र किं वदामः, प्रथमं यद् भवति पूर्वं परम् इति, पूर्वाक्षरं परम् अक्षरम् इति तत्र। सो तद्वयोः मध्ये किमपि भवति, तदा एव सन्धिः इति वदामः। द्वयमपि स्वरः भवति, स्वरौ भवतः, तर्हि स्वरसन्धिः। द्वयोः मध्ये एकरीत्या वी हैव टू गो रिवर्स्, विसर्गसन्धिः। तत्र पूर्वाक्षरे तत्र विसर्गः अस्ति, तर्हि विसर्गसन्धि इत्येव, वरि। अनन्तरं विसर्गः नास्ति, तर्हि ज्ञातव्यम् अन्यत् किम् अस्ति इति। द्वयमपि स्वरः अस्ति, स्वरसन्धिः, अन्य सर्वं व्यञ्जनसन्धिः इति ज्ञातव्यम्। अस्तु, तर्हि सन्धिविषये पठामः। अनन्तरं लौकिकन्यायः इत्युक्ते प्रथमपाठं
अग्रिमसप्ताहे वयं समापयितुं शक्नुमः। अस्तु। सो गृहपाठः इत्युक्ते भवत्यः तत्र प्रथमं पाठं सम्पूर्णं पठन्तु, अस्तु वा? पेज् 1 तः आरभ्य तत्र 24 पर्यन्तं 1 to 24 अस्तु वा? 1 to 24 पठन्तु, पठित्वा आगच्छन्तु। महोदय वयं प्रहेलिका अपि कण्ठस्थीकरणम् आवश्यकं वा? प्रहेलिका नास्ति। यावत् अहं स्मरामि कण्ठस्थीकरणं प्रायः नास्ति इति चिन्तयामि। तत्र सुभाषितमपि वा? सुभाषितं तत्र दीयते, अनन्तरं तत्र उत्तराणि लिखन्तु इति भवति। तत्र कदाचित् एतत् कर्तुं शक्नुमः। काण्टेक्स्चुयल् इत्युक्ते काव्यकथा इदानीम् अस्ति किल, काव्यकथातः किमपि स्वीकृत्य वदेयुः, अथवा प्रहेलिकादिषु एकं सामान्यं प्रश्नं ते पृच्छेयुः। इत्युक्ते उदाहरणं प्रहेलिका मध्ये प्रायः न भवेत्, एकवारं पश्यामः। तत्र अहमपि इदानीं न स्मरामि प्रश्नपत्रिका कथं भवति इति। पूर्वं एतत् सर्वं कण्ठस्थी करणीयम् इति जानीमः चेत् सम्यक् भवति। तर्हि एकवारं भवत्यः किं कुर्वन्तु, प्रथमं संस्कृतभारती वेब्सैट् अस्ति किल, sanskritbharati.org, तत्र गत्वा DLP विषये यदस्ति तद् किञ्चित् पठन्तु। तत्र परीक्षाविधानम् इत्यादिकं तत्र प्रायः सूचयन्ति ते। अनन्तरं प्रश्नाः सन्ति चेत् वयं पृच्छामः। तत्र DLP गणः अस्ति किल, तं प्रति वयम् ईमेल् भवतीषु एव काचित् ईमेल् प्रेषयित्वा पृच्छतु एवमस्ति इति। अस्तु वा? तर्हि पेज् 1 to 24 पठन्तु। अनन्तरम् अन्वयरूपेण तत्र परोपकारा इति श्लोकः, व्यासं वसिष्ठनप्तारम् इति द्वितीयश्लोकः, तद् द्वयं पठित्वा आगच्छन्तु। अस्तु। वयं मङ्गलश्लोकम् उक्त्वा विरमामः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शांति शांति शान्तिः। तत्र प्रश्नाः सन्ति वा कस्यापि?